ॐ नमो भगवते वासुदेवाय। अथ एकचत्वारिंशोऽध्यायः। श्रीशुक उवाच। स्तुवतस्तस्य भगवान् दर्शयित्वा जले वपुः। भूयः समाहरत् कृष्णो नटो नाट्यमिवात्मनः। सोऽपि चान्तर्हितं वीक्ष्य जलादुन्मज्ज सत्वरः। कृत्वा चावश्यकं सर्वं विस्मितो रथमागमत्। तमपृच्छद्धृषिकेशः किं ते दृष्टमिवाद्भुतं। भूमौ वियतितो ये वा तथा त्वां लक्षयामहे। अक्रूर उवाच। अद्भुतानि हयावन्ति भूमौ वियति वा जले। त्वयि विश्वात्मके तानि किं मे दृष्टं विपश्यतः। यत्राद्भुतानि सर्वाणि भूमौ वियति वा जले। तं त्वानुपश्यतो ब्रह्मन् किं मे दृष्टमिहाद्भुतम्। इत्युक्त्वा चोदयामास स्यन्दनं गान्धिनीसुतः। मथुरामनयद रामं कृष्णं चैव दिनात्यये। मार्गे ग्रामजना राजन्स्तत्र तत्रोपसङ्गताः। वसुदेवसुतौ वीक्ष्य प्रीता दृष्टिं न चाददुः। तावद् व्रजौकसस्तत्र नन्दगोपादयोऽग्रतः। पुरोपवनमासाद्य प्रतीक्षन्तोऽवतस्थिरे। तान् समेत्याह भगवान् क्रूरं जगदीश्वरः। गृहीत्वा पाणिना पाणिं प्रसृतं प्रहसन्निव। भवान् प्रविशतामग्रे सहयानः पुरीं गृहं। वयं त्विहावमुच्याथ ततो द्रक्ष्यामहे पुरीम्। अक्रूर उवाच। नाहं भवद्भ्यां रहितः प्रवेक्षे मथुरां प्रभो। त्यक्तुं नार्हसि मां नाथ भक्तं ते भक्तवत्सल। आगच्छयामगेहान्नः सनाथान् कुर्वधोक्षज। सहाग्रजः सगोपालैः सुहृद्भिश्च सुहृत्तम। पुनीः पादरजसा गृहान्नो गृहमेधिनां। यच्छौचेनानुतृप्यन्ति पितरः साग्नयः सुराः। अवनिज्याङ्घ्रियुगलमासीच्छ्लोक्यो बलिर्महान्। ऐश्वर्यमतुलं लेभे गतिं चैकान्तिनां तु या। आपस्तेऽङ्घ्र्यवने जन्यस्त्रीन् लोकान् पुनन्। शिरसा धत्तयाः सर्वः स्वर्याताः सगरात्मजाः। देवदेव जगन्नाथ पुण्यश्रवणकीर्तन। यदुत्तमोत्तमश्लोक नारायण नमोऽस्तु ते। श्रीभगवानुवाच। आयास्ये भवतो गेह महमार्यसमन्वितः। यदुचक्रद्रुहं हत्वा वितरिष्ये सुहृत्प्रियम्। श्रीशुक उवाच। एवमुक्तो भगवता सोऽक्रूरो विमना इव। पुरीं प्रविष्टः कंसाय कर्मावेद्य गृहं ययौ। अथापराह्णे भगवान् कृष्णः सङ्कर्षणान्वितः मथुरां प्राविशद गोपैर्दिदृक्षुः परिवारितः। ददर्शतां स्फाटिकतुङ्गगोपुर
द्वारां बृहद्धेमकपाटतोरणां ताम्रारकोष्ठां परिखादुरासदा मुद्यानरम्योपवनोपशोभितां सौवर्णशृङ्गाटकहर्म्यनिष्कुटैः श्रेणीसभाभिर्भवनैरुपस्कृतां वैदूर्यवज्रामलनीलविद्रुमैर्मुक्ताहरिद्भिर्वलभिषु वेदिषु जुष्टेषु ज्वालामुखरन्ध्रकुट्टिमे स्वाविष्टपारावतबर्हिनादितां संसिक्तरथ्यापणमार्गचत्वरां प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम् आपूर्णकुम्भैर्दधिचन्दनोक्षितैः प्रसूनदीपावलिभिः सपल्लवैः सवृन्दरम्भाक्रमुकैः सकेतुभिः स्वलङ्कृतद्वारगृहां सपट्टिकैः तां सम्प्रविष्टौ वसुदेवनन्दनौ वृतौ वयस्यैर्नरदेववर्त्मना द्रष्टुं समीयुस्त्वरिताः पुरस्त्रियो हर्म्याणि चैवारुरुहुर्नृपोत्सुकाः काश्चिद्विपर्यगधृतवस्त्रभूषणा विस्मृत्य चैकं युगलेष्वथापराः कृतैकपत्रश्रवणैकनूपुरा नाङ्क्त्वा द्वितीयं त्वपराश्च लोचनम् अश्नन्त्य एकास्तदपास्य सोत्सवा अभ्यज्यमाना अकृतोपमज्जनाः स्वपन्त्य उत्थाय निशम्य निःस्वनं प्रपाययन्त्योर्भमपोह्यमातरः मनांसितासामरविन्दलोचनः प्रगल्भलीलाहसितावलोकनैः जहारमत्तद्विरदेन्द्रविक्रमो दृशां ददच्छ्रीरमणात्मनोत्सवं दृष्ट्वा मुहुः श्रुतमनुद्रुतचेतसस्तं तत्प्रेक्षणोत्स्मितसुधोक्षणलब्धमानाः आनन्दमूर्तिमुपगुह्य दृशात्मलब्धं हृष्यत्वचो जहुरनन्तमरिन्दमाधिं प्रासादशिखरारूढाः प्रीत्युत्फुल्लमुखाम्बुजाः अभ्यवर्षन् सौमनस्यैः प्रमदाबलकेशवौ दध्यक्षतैः सोदपात्रैः स्रग्गन्धैरभ्युपायनैः तावानर्चुः प्रमुदितास्तत्र तत्र द्विजातयः ऊचुः पौरा अहो गोप्यस्तपः किमचरन्महत् याह्येतावनुपश्यन्ति नरलोकमहोत्सवौ रजकं कञ्चिदायान्तं रङ्गकारं गदाग्रजः दृष्ट्वा याचत वासांसि धौतान्यत्युत्तमानि च देह्यावयोः समुचिता न्यङ्गवासांसि चार्हतोः भविष्यति परं श्रेयो दातुस्तेनात्र संशयः स याचितो भगवता परिपूर्णेन सर्वतः साक्षेपं ऋषितः प्राह भृत्यो राज्ञः सुदुर्मदः ईदृशान्येव वासांसि नित्यं गिरिवने चराः परिधत्त किमुद्वृत्ता राजद्रव्याण्यभीप्सथ यातासु बालिशामैवं प्रार्थ्यं यदि जिजीविषा बध्नन्ति घ्नन्ति लुम्पन्ति दृप्तं राजकुलानि वै एवं विकथमानस्य कुपितो देवकीसुतः रजकस्य कराग्रेण शिरः कायादपातयत् तस्यानुजीविनः सर्वे
वासः कोशान् विसृज्य वै दुद्रुवुः सर्वतो मार्गं वासांसि जगृहेच्युतः वसित्वात्मप्रिये वस्त्रे कृष्णः सङ्कर्षणस्तथा शेषाण्या दत्तगोपेभ्यो विसृज्य भुवि कानिचित् ततस्तु वायकः प्रीतस्तयोर्वेषमकल्पयत् विचित्रवर्णैश्चैलेयैराकल्पैरनुरूपतः नानालक्षणवेषाभ्यां कृष्णरामौ विरेजतुः स्वलङ्कृतौ बालगजौ पर्वणि वसितेतरौ तस्य प्रसन्नो भगवान् प्रादात् सारूप्यमात्मनः श्रियं च परमां लोके बलैश्वर्यस्मृतीन्द्रियम् ततः सुदाम्नो भवनं मालाकारस्य जगमतुः तौ दृष्ट्वा ससमुत्थाय ननाम शिरसा भुवि तयोरासनमानीय पाद्यं चार्घ्यार्हणादिभिः पूजां सानुगयोश्चक्रे स्रक्ताम्बूलानुलेपनैः प्राहनः सार्थकं जन्म पावितं च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टा ह्यागमनेन वां भवन्तौ किल विश्वस्य जगतः कारणं परम् अवतीर्णा विहांसेन क्षेमाय च भवाय च न हि वां विषमा दृष्टिः सुहृदोर्जगदात्मनोः समयोः सर्वभूतेषु भजन्तं भजतोरपि तावाज्ञापयतं भृत्यं किमहं करवाणि वां पुंसोऽत्यनुग्रहो हेष भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजेन्द्र सुदामा प्रीतमानसः शस्तैः सुगन्धैः कुसुमैर्मालाविरचिता ददौ ताभिः स्वलङ्कृतौ प्रीतौ कृष्णरामौ सहानुगौ प्रणताय प्रपन्नाय ददतुर्वरदौ वरान् सोऽपि बभ्रे चलां भक्तिं तस्मिन्नेवाखिलात्मनि तद्भक्तेषु च सौहार्दं भूतेषु च दयां पराम् इति तस्मै वरं दत्त्वा श्रियं चान्वयवर्धिनीं बलमायुर्यशः कान्तं निर्जगाम सहाग्रजः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पुरप्रवेशो नाम एकचत्वारिंशोऽध्यायः।